नम उगणाभ्यः उगणाभ्यस्त्रिगुंहतेभ्यस्त्रिगुंहतेभ्य उगणाभ्यस्त्रिगुंहतेभ्यः हतेभ्यश्च सवोवश्च च वः नमो नमो वो नमः नमो नमः नमो वृत्सेभ्यो नमो नमो वृत्सेभ्यः वृत्सेभ्यो वृत्सपतिभ्यो वृत्सपतिभ्यो वृत्सेभ्यो वृत्सेभ्यो वृत्सपतिभ्यः वृत्सपतिभ्यश्च वृत्सपतिभ्यो वृत्सपतिभ्यश्च वृत्सपतिभ्यः वृत्सपतिभ्यः च वः नमो नमो वो नमः नमो नमः नमो व्रातेभ्यो व्रातेभ्यो नमो नमो व्रातेभ्यः व्रातेभ्यो व्रातपतिभ्यो व्रातपतिभ्यो व्रातेभ्यो व्रातेभ्यो व्रातपतिभ्यः व्रातपतिभ्यश्च च व्रातपतिभ्यो व्रातपतिभ्यश्च व्रातपतिभ्य इति व्रातपतिभ्यः सवोवश्च च वः नमो नमो वो नमः नमो नमः नमो गणेभ्यो नमो नमो गणेभ्यः गणेभ्यो गणपतिभ्यो गणपतिभ्यो गणेभ्यो गणेभ्यो गणपतिभ्यः गणपतिभ्यश्च गणपतिभ्यो गणपतिभ्यश्च गणपतिभ्यः चवोवश्च च वः नमो नमो वो नमः नमो नमः नमो विरूपेभ्यो विरूपेभ्यो नमो नमो विरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यो विश्वरूपेभ्यो विरूपेभ्यो विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्य विरूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्यो विश्वरूपेभ्यश्च विश्वरूपेभ्य विश्वरूपेभ्यः चवोवश्च च वः नमो नमो वो नमः नमो नमः नमो महद्भ्यो महद्भ्यो नमो नमो महद्भ्यः महद्भ्यः क्षुल्लकेभ्यः क्षुल्लकेभ्यो महद्भ्यो महद्भ्यः क्षुल्लकेभ्यः महद्भ्य महतेभ्यः क्षुल्लकेभ्यश्च क्षुल्लकेभ्यः क्षुल्लकेभ्यश्च सवोवश्च च वः नमो नमो वो नमः नमो नमः नमो रथिभ्यो नमो नमो रथिभ्यः रथेभ्यो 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 रथेभ्यः रथिभ्य इति रथिभ्यः रथेभ्यश्च च रथेभ्यो रथेभ्यश्च चवोवश्च च वः नमो नमो वो नमः नमो नमः नमो रथेभ्यो रथेभ्यो नमो नमो रथेभ्यः रथेभ्यो रथपतिभ्यो रथपतिभ्यो रथेभ्यो रथेभ्यो रथपतिभ्यः रथपतिभ्यश्च च रथपतिभ्यो रथपतिभ्यश्च रथपतिभ्य इति रथपतिभ्यः सवोवश्च च वः नमो नमो वो नमः नमो नमः सेनाभ्यः सेनाभ्यो नमो नमः सेनाभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यः सेनाभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यश्च सेनानिभ्यः सेनानिभ्यश्च सेनानिभ्य इति सेनानीभ्यः चवोवश्च च वः नमो नमो वो नमः नमो नमः नमः क्षत्रिभ्यः क्षत्रिभ्यो नमो नमः क्षत्रिभ्यः क्षत्रुभ्यः सङ्ग्रहीतृभ्यः सङ्ग्रहीतृभ्यः क्षत्रुभ्यः क्षत्रुभ्यः सङ्ग्रहीतृभ्यः क्षत्रिभ्य इति क्षत्रेभ्यः सङ्ग्रहीतृभ्यश्च सङ्ग्रहीतृभ्यः सङ्ग्रहीतृभ्यश्च सङ्ग्रहीतृभ्य इति सङ्ग्रहीतृभ्यः चवोवश्च च वः नमो नमो वो नमः नमो नमः नमस्तक्षभ्यस्तक्षभ्यो नमो नमस्तक्षभ्यः तक्षभ्यो रथकारेभ्यो रथकारेभ्यस्तक्षभ्यस्तक्षभ्यो रथकारेभ्यः रथकारेभ्यश्च रथकारेभ्यो रथकारेभ्यश्च रथकारेभ्य इति रथकारेभ्यः चवोवश्च च वः नमो नमो वो नमः नमो नमः नमः कुलालेभ्यः कुलालेभ्यो नमो नमः कुलालेभ्यः कुलालेभ्यः कर्मारेभ्यः कर्मारेभ्यः कुलालेभ्यः कुलालेभ्यः कर्मारेभ्यः कर्मारेभ्यश्च च कर्मारेभ्यः कर्मारेभ्यश्च चवोवश्च च वः नमो नमो वो नमः नमो नमः नमः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो नमो नमः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यो निषादेभ्यः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यः निषादेभ्यश्च च निषादेभ्यो निषादेभ्यश्च चवोवश्च च वः नमो नमो वो नमः नमो नमः इषुकृभ्यो नमो नम इषुकृभ्यः इषुकृभ्यो धन्वकृभ्यो धन्वकृभ्य इषुकृभ्य इषुकृभ्यो धन्वकृभ्यः इषुकृभ्य इति इषुकृतेभ्यः धन्वकृभ्यश्च धन्वकृभ्यो धन्वकृभ्यश्च धन्वकृभ्य इति धन्वकृतेभ्यः चवोवश्च च वः
नमो नमो वो नमः नमो नमः नमो मृगयुभ्यो नमो नमो मृगयुभ्यः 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 मृगयुभ्यगिति मृगयोभ्यः श्वनिभ्यश्च च श्वनिभ्यश्च स्वनिभ्यगिति स्वनिभ्यः चवावश्च च वः नमो नमो वो नमः नमो नमः नमस्वभ्यो नमो नमस्वभ्यः स्वभ्यश्वपदिभ्यः स्वभ्यश्वपदिभ्यः स्वभ्यगिति स्वभ्यः स्वपदिभ्यश्च च स्वपदिभ्यश्च स्वपदिभ्यगिति स्वपदिभ्यः चवावश्च च वः नमो नमो वो नमः नम इति नमः हरिः ॐ